अभिवादे अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। जम्मू कश्मीर क्षेत्रे तृतीयाय अन्तिमचरणाय च निर्वाचनपरः प्रचारः प्रवर्तमानः। जेपी नड्डा इत्यसौ अद्य कठुआ जनपदे स्वदलीय सामर्थ्यं जनता समक्षं प्रस्तूय मतदानाय सर्वान् सम्प्रेरयेत्। अपरत्र उमर अब्दुल्ला इत्यसौ निर्वाचनक्षेत्रत्रये कुर्यात् निर्वाचनपरं मार्गप्रचारम्। हरियाणा राज्यस्य निर्वाचनसङ्गरे वरिष्ठनेतारः विशेषतः संलग्नाः। गृहमन्त्री अमित शाहः अद्य रेवाड़ा, मुलाना, लाडवा इत्येतेषु विधानसभाक्षेत्रेषु सम्बोधयेत् जनसभाः। अथ बसपा इत्येतस्य दलस्य प्रमुखा मायावती फरीदाबाद नगरे कुर्यात् निर्वाचनपरं मार्गीयं प्रचारम्। महाराष्ट्र विधानसभा निर्वाचनस्य सज्जतां समीक्षितुं मुम्बई महानगरे सम्प्राप्तं निर्वाचनायोगदलम्। तत्र भवेयुः राजनीतिकदलैः विभागीयाधिकारिभिः च सह अद्य विशेषोपवेशनानि। विधानसभा कार्यकालः तत्र नवंबर मासस्य 26 दिनाङ्के समाप्यते। उपराष्ट्रपतिः जगदीप धनखड़वर्यः अद्य विश्व पर्यटन दिवस समारोहस्य कुर्यात् समुद्घाटनम्। पर्यटनम् अथ शान्ति इत्येतं विषयम् अवलम्ब्य अखिले देशे आयोजिताः स्युः अनेके विशेषकार्यक्रमाः अद्य। अन्ताराष्ट्रीयवार्तासु बेरूत् इत्यत्र इस्रायेलदेशीयैः निरन्तरप्रबलाक्रमणैः हिजबुल्लाह सङ्घटनं बहुशः ध्वस्तं गतम्। इस्रायेलदेशीयैः सैनिकैः यमनदेशात् क्षेपणीनां प्रयोगविषयः दृढीकृतः। प्रबलैः क्षेपण्यास्त्रैः तत्र जाताः प्रभूतविस्फोटाः। अथ क्रीडावार्तासु बांग्लादेशं द्वितीयनिकषस्पर्धायाम् अपि पराजेतुं क्रीडाङ्गणे अवतरेत् भारतीयं दलम्। अद्य प्रभृति कानपुरस्य ग्रीन पार्क इत्याख्ये क्रीडाङ्गणे आरभते द्वितीयानिकषस्पर्धा। प्रथमनिकषस्पर्धायां तु बांग्लादेशः भारतेन 80+200 धावनाङ्कैः आसीत् पराजितः। साम्प्रतं वार्ताः विस्तृतीकृताः। जम्मू कश्मीर क्षेत्रे जम्मू जनपदस्य 11 विधानसभा क्षेत्रेषु निर्वाचनसज्जता अन्तिमचरणे अस्ति। विधानसभा निर्वाचनस्य तृतीये अन्तिमे च चरणे अक्टोबर मासस्य प्रथमे दिवसे 12 लक्षाधिकाः मतदातारः स्वीयमताधिकारस्य प्रयोगं करिष्यन्ति। जम्मू जनपदे 11 विधानसभा क्षेत्राणि सन्ति, येषु आहत्य 77,912 लक्ष मतदातारः सन्ति। मतदातॄणां सुविधायै निर्वाचनायोगेन जनपदे 94,400 मतदानकेन्द्राणि निर्मितानि सन्ति। एतस्मिन् निर्वाचने 63,947 मतदातारः प्रथमवारं मतदानं करिष्यन्ति इति अवधेयास्पदम्। जम्मू कश्मीर विधानसभायाः तृतीयाय अन्तिमचरणाय च भारतीय जनता पार्टी इत्येतस्य दलस्य वरिष्ठप्रचारकाः अनुक्रमं प्रचारे लग्नाः दरीदृश्यन्ते। दलस्य राष्ट्रीयाध्यक्षः जेपी नड्डाः अद्य जम्मू कश्मीरं गच्छेत्। नड्डाः कठुआ क्षेत्रे अद्य विशालजनसभाम् अपि सम्बोधयेत्। सहैव असौ जम्मू कश्मीरक्षेत्रे अन्येषु सार्वजनिककार्यक्रमेषु अपि भागं गृह्णीयात्। ध्येयास्पदम् एतत् यत् जम्मू कश्मीर क्षेत्रे तृतीयचरणात्मकं मतदानम् अक्टोबर मासस्य प्रथमे दिनाङ्के भविष्यति। हरियाणा विधानसभा निर्वाचनम् अवलम्ब्य प्रचारः चरमं स्पृशति। हरियाणा विधानसभा निर्वाचनार्थम् अक्टोबर मासस्य 5मे दिनाङ्के मतदानं भविष्यति इति धिया तत्र सकलानि अपि राजनीतिकदलानि निर्वाचनप्रचारे सवेगं रतानि सन्ति। अत्र क्रमे भारतीय जनता पार्टी इत्येतस्य दलस्य पक्षतः निर्वाचनप्रचारनेतृत्वं गृहमन्त्री अमित शाह निभालयेत्। अथ असौ अद्य जनसभात्रयं तत्र राज्ये सम्बोधयेत्। अमित शाहस्य प्रथमा जनसभा रौली रेवाड़ी इति स्थले आयोजिता स्यात्। तदीया द्वितीया जनसभा मुलाना स्थले अथ दिनान्ते अमित शाहस्य अन्तिमा जनसभा हरियाणा राज्यस्य लाडवा स्थले आयोजिता भवेत्।
महाराष्ट्रे विधानसभा निर्वाचनम् अवलम्ब्य सज्जताः सवेगं समाचर्यमाणाः सन्ति। तावत् महाराष्ट्रे आगामि विधानसभा निर्वाचनगतानां सज्जतानां समीक्षायै मुख्य निर्वाचनायुक्तस्य राजीव कुमारस्य नेतृत्वे निर्वाचनायुक्तः ज्ञानेश कुमारः डॉक्टर एस संधु इत्येषः अथ आयोगस्य एकं प्रतिनिधिमण्डलं च महाराष्ट्रराज्यस्य मुम्बईनगरम् अगच्छन्। द्विदिनात्मके एतस्मिन् यात्राप्रसङ्गे महाराष्ट्र विधानसभा निर्वाचनम् आलक्ष्य निर्वाचनायोगस्य अधिकारिणाम् एषा यात्रा महत्त्वपूर्णा कथ्यते। निजयात्रावधौ आयोगदलं तत्र निर्वाचनप्रक्रियासम्बद्धैः वरिष्ठाधिकारिभिः समं मन्त्रणां समाचरिष्यति। पर्यटन मंत्रालयः अद्य नवदिल्ल्यां पर्यटनम् अथ शान्तिः इत्येतस्मिन् विषये ऐषमः विश्वपर्यटनदिवसः आयोजयति। एषः कार्यक्रमः विकास वैश्विक सद्भाव समेधनम् उद्दिश्य पर्यटनस्य भूमिकां प्रदर्शयेत्। उपराष्ट्रपति जगदीप धनखड़ वर्यः कार्यक्रमम् एतं सम्बोधयेत्। अत्रावसरे केन्द्रीय पर्यटन संस्कृति मंत्री गजेन्द्र सिंह शेखावतः अथ केन्द्रीय सूचना प्रसारण मंत्री अश्विनी वैष्णवः अपि तत्र उपस्थितौ स्याताम्। अत्र कार्यक्रमे पर्यटन मंत्रालय पक्षतः सर्वोत्तम पर्यटन ग्राम पुरस्कार विजेतुः नाम अपि उद्घोषितं गतः स्यात्। लोकसभाध्यक्षः ओम बिरला इत्यसः अद्य आइजोल स्थले सीपीए इंडिया क्षेत्र जोन 3 इत्येतस्य 21तमस्य वार्षिकसम्मेलनस्य उद्घाटनं कुर्यात्। अत्रावसरे लोकसभाध्यक्षः तत्र उपस्थितान् प्रतिभागिनः सम्बोधयेत्। कार्यक्रमे मिजोरम राज्यस्य मुख्यमंत्री लाल तुहोमा इत्येषः राज्यसभायाः उपसभापतिः हरिवंशः अपि उपस्थास्यतः। अत्रान्तरे लोकसभाध्यक्षः मिजोरम विधानसभायाः ग्रन्थालये अभिलेखागार प्रकोष्ठम् अपि उद्घाटयेत्। एतत् द्विदिनात्मकं सम्मेलनं श्वः अर्थात् सेप्टेम्बर् मासस्य 28तमे दिनाङ्के लोकसभाध्यक्षस्य ओम बिरला इत्येतस्य भाषणेन समं सम्पन्नं भविष्यति। भारत प्रशासनेन सुरक्षा व्यवस्थाः समीक्ष्य अरुणाचल प्रदेशस्य 3 जनपदेषु अथ नागालैंड राज्यस्य 8 जनपदेषु सशस्त्रबल विशेषाधिकाराधिनियमः 6 मासेभ्यः विस्तारितः अस्ति। सहैव अरुणाचल प्रदेशस्य नामसाई जनपदस्य अथ नागालैंड राज्यस्य च 5 जनपदानां केषुचित् क्षेत्रेषु आप्स्पा इत्येषः विशेषाधिकाराधिनियमः 6 मासान् यावत् विस्तारितः। एतदन्तर्गतम् अशान्तक्षेत्रेषु नियोजित सशस्त्रसेनार्थं न्यायव्यवस्थास्थापनाय केचन व्यापकाधिकाराः प्रदत्ताः सन्ति। हिमाचल प्रदेशस्य विपक्षस्य नेता जयराम ठाकुरः कांग्रेस दलस्य आश्वस्तीनां विषये कांग्रेस प्रशासनम् आक्षिप्तवान्। असौ उक्तवान् यत् कांग्रेस दलेन प्रथम मन्त्रिमण्डले महिलाभ्यः सार्धैकसहस्ररूप्यकाणि 1 लक्षं वृत्तयः 300 यूनिट् इति मानं यावत् निःशुल्क विद्युत् प्रदानस्य प्रतिज्ञा इत्येतत् सर्वं कांग्रेस दलेन वस्तुतः न पूरितम् इति। प्रदेश के लोगों को बहुत निराशा है वर्तमान सरकार से और मुझे लगता है कि गलतफहमी अब सब लोगों की दूर होनी चाहिए। अभी सरकार आने के बाद जो गारंटियां दी थी वो गारंटियां तो आपके सामने हैं। महिलाओं के लिए जो कहा था कि 1500 रुपए देने की बात, अब बातें ये भी चल रही है जो दिया है उसको वापस भी लिया जा सकता है बोलते हैं। ये जरूरी नहीं है कि जो दिया है वो दे ही दिया है। तो इसलिए बहुत सारी चीजें हैं। मैं इतना ही कहूँगा कि वर्तमान सरकार के इसका जिक्र आजकल जो है हमारे पड़ोस के राज्यों में खूब हो रहा है इनकी गारंटियों का, कि कैसी कैसी गारंटियां दी थी और उन गारंटियों से किस प्रकार से मुख्यमंत्री मुकर गए हैं। और मुख्यमंत्री जी ने कई जगह इस बात का जिक्र कर दिया, ये गारंटी सुक्खू ने नहीं दी है, जिनने दी है उनसे पूछो। पश्चिम बंगाल राज्यस्य आर्जिकर इत्याख्ये चिकित्सा महाविद्यालये प्रशिक्षुचिकित्सिकायाः दुष्कर्म हत्यापरं प्रकरणम् आश्रित्य भाजपा इत्येतस्य दलस्य विरोधप्रदर्शनं राज्यप्रशासनविरुद्धं तावत् निरन्तरमेव जायमानमस्ति। केन्द्रीयमन्त्री अथ पश्चिमबंगालराज्ये भाजपा इत्येतस्य दलस्य प्रदेशाध्यक्षः सुकान्त मजूमदार इत्यसौ उक्तवान् यत् दुर्गापूजोत्सवस्य अवसरे वयं न कथमपि विरोधप्रदर्शनं विधास्यामः इति। असौ अवदत् यत् दुर्गापूजोत्सवात् पश्चात् भाजपा इत्येतत् दलपक्षतः पुनः विरोधप्रदर्शनं पूर्ववदेव जायेत, यस्य उद्देश्यं मुख्यमन्त्रिपदासीनायाः ममता बनर्जी इत्येतस्याः स्वपदात् त्यागपत्रप्रदानम् इत्येव भवेत्।
संयुक्तराष्ट्रस्य सुरक्षापरिषदः परिष्कारसम्बद्धं G4 इत्येतस्य समूहस्य सदस्यदेशानां मन्त्रिस्तरीयसमुपवेशनम् अनतिचिरमेव सम्पन्नम्। मन्त्रिस्तरीयसमुपवेशनस्य सत्रे तावत् भारतस्य विदेशमन्त्री डॉ एस जयशङ्करः, ब्राजील, जर्मनी, जापानदेशानां च विदेशमन्त्रिणः अपि प्रतिभागं वहितवन्तः। समुपवेशने हि सर्वैः सम्मिल्य संयुक्तराष्ट्रसुरक्षापरिषदि परिष्कारपराः सम्भावनाः समालक्ष्य चर्चा कृता। G4 इत्येतस्य समूहस्य सदस्यदेशानां मन्त्रिवृन्देन संयुक्तराष्ट्रसम्बद्धायाः बहुपक्षस्तरीयव्यवस्थायाः समक्षं वर्तमानानां महत्त्वपूर्णसमाह्वानानां विषये अपि विमर्शः विहितः। तत्र उपस्थितैः सर्वैः चतुर्भिः अपि मन्त्रिभिः संयुक्तराष्ट्रस्य सुरक्षापरिषदि स्थायीसदस्यतावर्गस्य अथ अस्थायीसदस्यतावर्गस्य च देशानां संख्यायाः विस्तारार्थमपि आह्वानं विहितम्। अन्ताराष्ट्रिय शान्तिसुरक्षायां महत्त्वपूर्णं योगदानं दत्तवन्तः दीयमानाः च अन्ये अपि देशाः नाम ते विकासशीलाः एव कथं न भवेयुः। वैश्विकविषयेषु तेषां देशानां सहभागिता प्रामुख्यं च उररीकृत्य तैः देशाः सुरक्षापरिषदि उक्तयोः सदस्यतावर्गयोः नूनं सम्मिलिता भवेयुः। तदर्थं चतुर्णां देशानां विदेशमन्त्रिषु सहमतिः जाता। अथ अग्रिमवर्षे संयुक्तराष्ट्रस्य 80तमे वर्षपूर्त्यवसरे सुरक्षापरिषदि परिष्कारः यथाशक्यम् आपादनीयः इति दृढतया स्वीकृतं गतम्। ध्यातव्यमेतत् यत् संयुक्तराष्ट्रस्य सुरक्षापरिषद् महत्त्वपूर्णं स्थानम् आवहति, यत्र साम्प्रतं संयुक्तराज्य अमेरिका, ब्रिटेन्, फ्रान्स्, रशिया, चीनदेशाः स्थायीसदस्यत्वेन सन्ति सक्रियाः इति। रशिया देशस्य राष्ट्रपतिः व्लादिमीर् पुतिन् इत्यसौ पुनरपि पश्चिमदिग्वर्तिदेशान् परमाण्वस्त्रसंहृताक्रमणपरया तर्जनया भयाक्रान्तान् अकरोत्। पुतिन् इत्यसौ तावत् स्पष्टतया उक्तवान् यत् यदि यूक्रेनदेशस्य क्षेपण्यास्त्रैः रशियादेशः एवमेव दिनानुदिनं क्षतिमवाप्नुयात् तदा असौ साक्षादेव परमाण्वस्त्रसंहृताक्रमणेन सर्वान् सन्त्रसेत्। संयुक्तराज्यामेरिकादेशस्य उपराष्ट्रपतिपदासीना कमला हैरिस् इत्येषा उक्तवती यत् यूक्रेनदेशस्य सम्प्रभुक्षेत्राणां त्यागपरः प्रस्तावः नैव शान्तिपरः, प्रत्युत एषः आत्मसमर्पणपरः प्रस्तावः अस्ति। डेमोक्रेटिक् दलस्य राष्ट्रपतिपदप्रत्याशिनी कमला हैरिस् इत्येषा व्हाइट हाउस इत्यत्र यूक्रेनदेशस्य राष्ट्रपतिं वोलोडिमिर् जेलेन्स्की इत्येतं मिलितवती। अत्रान्तरे जेलेन्स्की इत्येषः यूक्रेनदेशस्य विमानसुरक्षायाः भूयोऽपि सुदृढीकरणार्थं बलं प्रदत्तवान्। भारत बांग्लादेशयोः मिथः निकषस्पर्धाद्वयसमन्वितायाः श्रृङ्खलायाः द्वितीया अन्तिमा च स्पर्धा अद्य कानपुरस्य ग्रीन पार्क इत्याख्ये क्रीडाङ्गणे क्रीड्येत। भारतीयदलं निकषशृङ्खलायां हि एतस्यां स्पर्धामेकां विजित्य अग्रत्वं भजते। भारतीयदलेन वस्तुतः चेन्नईनगरे क्रीडितायां प्रथमनिकषस्पर्धायां 80+200 धावनाङ्कैः विजयः प्राप्तः आसीत्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।